सर्वत्र गोविन्दनाम सङ्कीर्तनं गोविन्द गोविन्द नारायण अखिलगुरो भगवन्नमस्ते श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। स्वायम्भुवो मनुरतो जनसर्गशीलो दृष्ट्वा महिमसमये सलिले निमग्नां स्रष्टारमाप शरणं भवदङ्घ्रिसेवा तुष्टाशयं मुनिजनैः सह सत्यलोके कष्टं प्रजाः सृजति मय्यवनिर्निमग्ना स्थानं सरोजभव कल्पय तत्प्रजानाम् इत्येवमेव कथितो मनुना स्वयंभूः अम्बोरुहाक्ष तव पादयुगं व्यचिन्तेत् आहा विभो जलमहं न्यपिबं पुरस्ताद् अद्यापि मज्जति मही किमहं करोमि इत्थं त्वदङ्घ्रियुगलं शरणं यतोऽस्य नासापुडात् समभव शिशुकोलरूपी अङ्गुष्टमात्रवपुरुत्पतितः पुरस्तात् भूयोत कुम्भिसदृशः समजृम्भतास्त्वम् अभ्रे तथाविधम् उदीक्ष्य भवन्तमुच्चैः विस्मेरतां विधिरघात् सगसूनुभिः स्वैः कोऽसौ वचिन्त्य महिमा किटिरुत्थितो मे नासापुडात् किमु भवेत् अजितस्य माया इत्थं विचिन्तयति दातरि शैलमात्रः सद्यो भवन् किल जगज्जितघोरघोरं तं ते निनादमुपकर्ण्य जनस्तपस्ताः सत्यस्थिताश्च मुनयो नुनुवुर्भवन्तं तत्स्तोत्रः शूलमणः परिनद्य भूयः तोयाशयं विपुलमूर्तिरवातरस्त्वम् ऊर्ध्वप्रसारि परिधूम्रविधूतरोमा प्रोक्षिप्तबालधिरवाङ्मुखघोरगोणः तूर्णप्रदीनजलदः परिघूर्णदक्ष्णा स्तोतृन्मुनिन् शिशिरयन् अवतेरितत्वम् अन्तर्जलं तदनु सङ्कुलनक्रचक्रं भ्राम्यत्तिमिङ्गिलकुलं कलुषोर्मिमालम् आविश्य भीषणरवेण रसातलस्थान् आकम्पयन् वसुमतीम् अगवेशयस्त्वं दृष्ट्वा तदैत्यहतकेन रसातलान्ते संवेशितां झटिति कूटकिटिर्विभो त्वम् आपातुकान् अभिगणय्य सुरारिखेटान् दंशाङ्कुरेण वसुधाम् अददा सलीलम् अभ्युद्धरन् अतधरां दशनाग्रलग्नम् उस्ताङ्कुराङ्कित इवाधिकपीबरात्मा उद्धूतघोरसलिलाज्जलधेर्उदञ्चन् क्रीडावराहवपुरीश्वर पाहि रोगात् नारायण अखिलगुरो भगवन्नमस्ते श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः।